अस्मद्गुरुभ्यो नमः श्रीगोविन्दगोविन्दगोविन्द एवविशेषणविशिष्टायाम् अस्यां शुभतिथौ श्रीमद्खिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं अवतीर्णस्य श्रीभूनीलासमेत श्री श्रीनिवासस्वामिन् श्री श्रीविजयलक्ष्मीदेवता लोककल्याणार्थं श्रीषडगोपमुनीन्द्र अष्टोत्तरशतनामार्चनम् आचार्यश्रीहस्तेन कारयिष्ये मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रीवरम् प्रणमा मूर्धुना केशवाय नम ओं नारायणाय नम ओम माधवाय नम ओम गोविंदय नम ओं विष्णव नम ओं मधुसूदनाय नम ओं त्रिविक्रमा नम ओं वामनाय नम ओम श्रीधराय नम ओम ऋषिकेशाय नम ओं पद्मनाभाय नम ओम दामोदरा नम ओम संकर्षनाय नम ओं वासुदेवाय नम ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ मधोक्षजाय नमः ॐ ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ श्रीमते नमः ॐ पराङ्कुशमुनये नमः ॐ शगोपाय नमः ॐ शमोदधये नमः ओं मुकुलाभरणय नम ओं योगिप्रवराय नम ओं भक्तिभूषणाय नम ओं हूँकारर्धूतठवायुपराक्रमा नम ओं कलिप्रारंभसम भूताय नम ओं कलिमशनाशनाय नम ओं लक्ष्मीनाथ दयाबसाजाए नम ओं सात्काग्रणय नम ओं प्रपन्नजनकूटस्थाय नम ॐ प्रकृष्टज्ञानसेवधिये नमः ॐ देवाधिराजपादाब्दसेवोन्मुखस्वयाञ्छिताय नमः ॐ नित्यमुक्तो मुक्षुर्येत्येवमाशङ्कनोचिताय नमः ॐ क्षुत्पिपासादिदूरस्थाय नमः ॐ क्षुद्रमर्त्यावेक्षकाय नमः ॐ वेदार्थमयवाग्गात्रे नमः ॐ वेदाभ्यतिकसूक्तिताय नमः ॐ चतुर निगमा पर्याये चतुर दिव्य प्रबंधकुर्ते नमः ॐ कृष्ण दुष्णा तत्पुनः नमः ॐ नाम शेषित दुर्मता यः नमः ॐ दुर्मत अध्वान्त मार्तांडा यः नमः ॐ मार्तांडा थीके फास्वरा यः नमः ॐ सी वैष्णवमतो धर्त्रे नमः ॐ हार्दद अध्वान्त नमः ओं मधुसूदन पाबृंगाए नम ओं दुस्स दूरगाय नम ओं भगवद्गुण दुग्धाधिर्मंधन विचक्षणा नम ओं विचक्षण महाविद्व्याजवाक्त नम ओं परम सागराय नम हैं। ओं सागराभ्यतिक्रेम भूतसाक्षात्ताच्युताय नम ओम अपरोक्ष समस्ताय नम ओं सर्वाथन सूक्ति काय नम ओं परवूक्तिवर्शुकाय नम ओं सत्सं्रदाय साराथनसूक्ति सम्रदाए नम ओं भगवद शीर्षस्थाय नम ओं भगवदारागाय नम ओं परम व्योम निलयाद्भुत चेषितबोधकाय नम ओं क्षीर सिंधुशयानंदगुणोत्कर्ष प्रपंचकाय नम ओं सर्वां भगवत्साक्षात्कार समर्दीय नम ओं ताम्रपर्णी तटोद्भूताय नमः ॐ तिन्त्रिणी मूलमाश्रिताय नम ओं सुदूरायात तो मधुरक सेवितय नम पादुका भगवत्पादुकाभूताय नमः ओं भूतभव्यादर्शनाय नम ओं नाथ योगितपश्चरिया प्रसन्न निजमानसा नम ओं भक्ति प्रभाव प्रभावताभुत भावपरंपराय नम मूर्धन्यस्त मूर्धन्यस्तदाबुजा नम ओं ललना भावना भुक्तपुरशोत्तम नायकाय नम ओं जननी वचन वचनसृष्टीकृत व्यामोह वैभवाय नम ం సఖీవచన సువ్యక్తికృత్య గుణాయ నమ ఓం సాధుసాచితిక సద్వృందర్వస్వాయితూ నమ ఓం నిర్గుణ బ్రహ్మవాదే భ మదమర్దనకేసరినే నమ ఓ రామకృష్ణాదిసత్కీర్తికీర్తనోత్ఫుల మానసాయ నమ ఓ సౌరిచితరిద్రాత్మసవాస ओम जुगुप्सुताये नम नमः ओम भगवत विरहोत्पन्न भगवदीपन्नवर्णाचित विग्रहाय दत्त ओं जाता हर्ष प्रकाशनाय ओम विष्णु पारम्य निष्कर्ष नैपुण्य प्रथमास्पदाए ओम ओं ज्ञान मुद्रा दुर्जन दुर्मदाए नमः ॐ कृष्णसौलभ्यसौशील्याद्युपदेशविषालदाय नमः ॐ हैकामुश्रिकैश्वर्यकैवल्यादिविदूषकाय है नमः ॐ है। बान्धवाभासलोलत्वनिरासोन्मुखसूक्तिदाय नमः ॐ भगवद्दिव्यमहिषीसाधन्याञ्छितविग्रहाय नमः ॐ सौमित्रिभर्तश्वेतप्रह्लादादिवमास्पदाय नमः ॐ वासुदेवसमे समे सर्वम् इति निष्कर्षभासुराय नमः ॐ असन्दिग्धाविवर्यस्य दिव्यशास्त्रार्थवर्षुकाय नमः ॐ देवतान्तरवैमुख्यप्राधान्यप्रतिपादकाय नमः ॐ सुज्ञानपरिपाकात्मज्ञानाद्यास्पदमानसाय नमः ॐ विलम्बिरोषप्रत्यस्य प्रत्ययस्य नमः ॐ श्रीवैष्णवाभिवृद्ध्यर्थमङ्गलाशास्तिगायकाय नमः ॐ मोहशालीति मोहशालीतिविसृताय नमः ॐ अर्चावतारसौलभ्य उपपादविलक्षणाय नमः ॐ श्रीमस्सुन्दरबाह्ङ्गसौन्दर्यानुभवोत्सुकाय नमः ॐ वेङ्कटाद्रीशकैङ्कर्यस्पृहा मेधुरमानसाय नमः ॐ कुरुकापुरनाथादिनाथपारम्यबोधकाय नमः ॐ तिरुक्कुरुङ्गुडिक्षेत्रपूर्णलावण्यविग्रहाय नमः ॐ तोतात्रिनाथ भगवत् आह्वान् व्यवसायवते नमः ॐ अपर्याप्तामृतामेय अपर्याप्तामृतामेयभोग्यताकृष्टमानसाय नमः ॐ वल्लबाल् क्षेत्रयात्रेप्सा मात्रव्यामुग्धचित्तकाय नमः ॐ तिरुवन्मण्डुदेशेषविश्लेषप्रथितव्रताय नमः ॐ तिरुवन्नगराधीशाद्भुतशक्तिप्रकाशकाय नमः ॐ यमलक्षेत्रदेवेशपद्माक्षप्रेमविक्लवाय नमः ॐ तिरुक्कोलूरुवित्तेशप्राण्यातिशयोज्ज्वलाय नमः ॐ श्रीरङ्गेशे सन्दत्तव्यामोहातिशयाञ्चिताय नमः ॐ तिरुप्पेरे स्थलाधीशाभिनिवेशवशंवदाय नमः ॐ तिरुवारुन्विलयक्षेत्रश्रीषकैङ्कर्यपृष्ठधियै नमः ॐ बृहश्चरस्थलाधीशसशाशोक्तनिजस्थितये नमः ॐ तिरुवन्परिसारेशसौकुमार्यविभावनाय नमः ॐ तिरुचित्तार्भगवत्सौर्यवीर्यप्रसन्नहृदे नमः ॐ तिरुक्कलित्ताननाथसौहार्दानुभवोन्मनसे नमः ॐ श्रीमद्व्याघ्रपुराधीश श्रीवैलक्षण्य श्रीवैलक्षण्यविमुग्धये नमः ॐ स्वबुभुक्षोपचापल्यमूर्तित्रितयकिङ्कराय नमः ॐ काट्करैक्षेत्रनाथीय महागुणविभावनाय नमः ॐ तिरुमूलिक्कलैक्षेत्रनाथलावण्यलोलुपाय नमः ॐ तिरुनावाय विख्यातस्थलयात्रामनोरथाय नमः ॐ श्रीकृष्णपुरराक्षौरिमोक्षदातृत्वचिन्तकाय नमः ॐ मोहनक्षेत्रनाथोक्तमार्गबन्धुत्वहर्षिताय नमः ॐ अनन्तशेनक्षेत्रसेवा हेवाकसम्भृताय नमः ॐ तिरुवाट्टारुभगवद्दर्शितप्रेमविस्मिताय नमः ॐ स्वप्राकृतवपुर्मुग्धवनाधीशोपदेशकृते नमः ॐ स्वाङ्गीकारावकाशेप्सु बृहस्पूरी सहर्षिताय नम ओं अर्चिरादिमवादन विबोधकाय नम ओं अतिस्वीयातपूर्ति हर्षितधवाय नम ओं स्थलाभवृष्टलक्षीस मुखोल्लास प्रहर्षिताय नम ओं प्रपन्नजन सौभाग्यमूर्ति अर्चाूर्तिदर्शकाय नम ॐ श्रीमते षठगोपाय नमः ॐ श्रीमहालक्ष्मी नमः ॐ श्रीविजयलक्ष्मी नमः ॐ श्री भूदेव्यै नमः ॐ श्रीनीलादेव्यै नमः ॐ श्री गोदादेव्यै नमः ॐ श्री अनन्ताय नमः ॐ श्रीगरुडाय नमः ॐ श्रीमते विश्वक्सेनाय नमः ॐ श्रीपराङ्कुशाय नमः ॐ श्रीमते रामानुजाय नमः ॐ श्रीमद्वरवरमुनये नमः ॐ स्वाचार्येभ्यो नमः ॐ पूर्वाचार्येभ्यो नमः ॐ समस्तपरिवाराय सर्वदिव्यमङ्गलविग्रहाय श्रीमते नारायणाय नमः ॐ अस्मद्गुरुभ्यो नमः श्रीनगर्यां महापुर्यां ताम्रपर्ण्युत्तरे तटे श्रीतिन्त्रिणीमूलधाम्ने शठगोपाय मङ्गलम् जय नारायण